सततं चिन्तयामि दीर्घमाधवाभ्यां चरणारविन्दगले ध्यानवस्पाणिं समर्पयामि निवेदयामि नमस्करोमि नमो नमः ततः आचार्य आचमनवर्धनादिकं कृत्वा आसनसध्यादिकं कुर्यात् हस्ते पुनरवस्पाशतं गृहीत्वा धरित्रीदेवीं प्रार्थयेत् ॐ स्वर्णगर्भावसुधे सकलजीवगणीं धारयत् पृष्ठदेशे नानाविधं सुवाक्यां ददति प्रतिदिनं प्राणिनां प्राणरक्षे कर्मारम्भे तवाद्ये तव पदयुगले चिन्तयेत् वातदेवी दत्तमर्घ्य गृहाणां तमभितवरदा पृथिवीं च पार्थये धरित्रीदेव्याः समर्पयामि ॐ अधरशक्तये नमः प्रकृते नमः कुरमाय नमः अनन्ताय नमः पृथिव्यै नमः ततः पृथिवीदेव्यै गन्धे नमः पुष्पाणि नमः सुधुपं स्वादिपं स्वाहा धूपदीपार्थमल्यार्थम् आचमनीयं सुधां नमः ततोऽर्घ्यं च दद्यात् ॐ वसुधेः मकरभासि शेष्यतो परिसायिनीं पूजार्थं देहि मे स्थानं गृहाणार्घ्यं धरित्री मे ॐ दीक्षादृष्ट्वा महाकाय कल्पन्तो दहनोपवान् भैरवाय नमस्तुभ्यम् अनुज्ञानतु महर्षे ॐ आसनमन्त्रस्य मेरे पृष्ठरसिर्दयच्छं नमः श्री गुरुमदेवता